ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तैषः शिवतमा शिवम् बभूव ते तनुः शिवा शरव्यायातपतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनि तयानस्तनुभाषन्तमया गिरिशन्ताभिषाकशीः यामिषुम् गिरिशन्तहस्ते विपर्षस्तवे शिवाम् गिरिप्रधाम् कुरु वाहिपुंसीः पुरुषम् जगत शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असत अद्य वोचगति भक्ता प्रथमो देव्योऽभिषक अहेकुश्च सर्वाञ्चम्बयत् सर्वाश्रयातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये क्षेमागम् रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागम् हेणीमहे असंख्योपसर्पति नीलग्रीवो विलोहितः हृदयम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वा भूतानि सदृष्टो मृणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अथो ये अस्य सत्त्वानोऽहम् तेभ्यो करम् नमः प्रमुञ्चतन्वनस्तमुपयोरात्नियोर्जाम् याश्च ते हस्तैषवः पदाता भगवो वप अवदत्यतनुस्त्वगुम् सहस्राक्षशतेषु ते निषेर्यशल्या नामुखा शिवो नः सुमना भव दिज्जम् दरुक्कपर्दिनो विशल्यो वानबागुम् उत अनेशन्नस्येष आगुरस्य निषङ्गतिः या ते हेतिर्मीनुष्टवहस्ते बभूव ते तनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्याम् तव तन्वने परिधेदन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुतिष्ठवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ शान्ति शान्ति शान्तिः।